गुरु परंपराभ्यो नमः। यस्या भवत् भक्त जनार्ति हन्तु पितृत्वमन्ये स्वविचार्य तूर्णम् स्तम्भेऽवतारस्तम् अनन्यलभ्यम् लक्ष्मीनृसिंहम् शरणम् प्रपद्ये। श्रीमद्रङ्ग षठारि संयमिवरात् लब्धागमान्तद्वयम् श्रीमद्वीर रघुद्वहान्ति षठजित् पादारविन्दाश्रयम् श्रीमद्वेदवतंस देशिकयतेः कारुण्यवीक्षास्पदम् सेवे रङ्गधुरीण शासनवशम् नारायणम् योगिनम् श्रीमते श्रीलक्ष्मीनृसिंह दिव्यपादुकासेवक श्रीवंशटगोप श्रीनारायणयतीन्द्रमहादेशिकाय नमः। विज्ञाप्यते अथेदम् प्रकाश्यते श्रीमद्वेदमार्गप्रतिष्ठापनाचार्य परमहंसपरिव्राजकाचार्य सर्वतन्त्रस्वतन्त्रोभयवेदान्ताचार्य श्रीभगवद्रामानुजसिद्धान्तनिर्धारणसार्वभौमानाम् पूज्यपादानाम् वेदशास्त्रसंरक्षणतत्पराणाम् श्रीअहोबिलमठाधीशानाम् अनन्तश्रीविभूषितानाम् श्रीमद्वेदमार्गे इत्यादि बिरुदावली विभूषितानाम् श्रीलक्ष्मीनृसिंहदिव्यपादुकासेवक श्रीवंशटगोपश्रीनारायणयतीन्द्रमहादेशिकानाम् अनुग्रहेण कृष्णयजुर्वेदीयब्राह्मणम् आरण्यकोपनिषत्सहितम् श्रीचरणैः श्रीमुखप्रदानेन महान् अनुग्रहः कृतः इति कृतज्ञतापूर्वकम् होबिलमठाधीशान् अस्मदाचार्यवर्यान् मुहुः मुहुः प्रणम्य विज्ञापयामि।